राष्ट्रपितुः महात्मा गान्धेः पूर्वप्रधानमन्त्रिणः लाल बहादुर शास्त्रीवर्यस्य जन्मजयन्ती अद्य। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च राजघाट इत्यत्र श्रद्धाञ्जलिम् अर्पयेयुः। सर्वधर्मप्रार्थनासभायाः अपि आयोजनम्। अद्य राजस्थान मध्यप्रदेशयोः प्रवासं करिष्यति प्रधानमन्त्री मोदी। चित्तौडगढ़ नगरे प्रायः 7 सहस्रकोटिरूप्यकाणां विकासपरियोजनानां करिष्यति शुभारम्भम्। सार्वजनिकयात्राम् अपि तत्र सम्बोधयिष्यति। प्रधानमन्त्री अद्य ग्वालियर नगरात् मध्यप्रदेशराज्याय 19 सहस्रकोटिरूप्यकाधिकाः विकासपरियोजनाः उपायनीकरिष्यति। प्रधानमन्त्री ग्रामीण आवास योजनान्तर्गतं निर्मितेषु गृहेषु प्रवेशारम्भः अद्य। बिहार, झारखंड, ओडिशा, छत्तीसगढ़, केरल इत्येतेषु राज्येषु अद्य अतिवृष्टेः संभावना। आगामिषु 3 दिनेषु पूर्वोत्तरस्थितेषु 7 राज्येषु अपि भवितुमर्हति अतिवृष्टिः। स्पेन् देशस्य कस्मिंश्चित् नाइट क्लब इत्यत्र अग्निकारणेन 13 जनाः मृताः, अनेके लुप्ताः। अग्नेः कारणम् एतावता अपि न स्पष्टम्। मृतकानां संख्या वृद्धा स्यात्। एशिया क्रीडासु गतदिने भारतेन एकस्मिन्नेव दिने सर्वाधिकपदकानि विजित्य इतिहासः रचितः। 3 स्वर्णपदकानि समेत्य 15 पदकानि अर्जितानि। अद्य तावत् एथलेटिक्स्, अश्वारोहणं, टेबल टेनिस् इत्येताः क्रीडाः समेत्य अन्यक्रीडाभ्यः अपि पदकार्जनस्य आशा। अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। अद्य देशे राष्ट्रपितुः महात्मा गान्धीवर्यस्य 54-उत्तरैकशततमी जन्मजयन्ती आमान्यते। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडवर्यः, प्रधानमन्त्री नरेन्द्र मोदी, अन्ये च गणमान्याः राष्ट्रपित्रे राजघाट स्थिते समाधौ श्रद्धासुमनांसि अर्पयिष्यन्ति। ततः परं सर्वधर्मसभायाः आयोजनम् अपि तत्र भविष्यति। ध्येयास्पदं यत् महात्मा गान्धेः जन्म 1918-तमे वर्षे अक्टोबर् मासस्य 2 दिनाङ्के गुजरातस्य पोरबन्दर् इत्यत्र अभवत्। आङ्ग्लजनेभ्यः स्वतन्त्रतायै महात्मा गान्धीवर्यस्य अभूतपूर्वं योगदानं नैव विस्मर्यते। तेन विहितैः सङ्घर्षैः अद्य वयं स्वतन्त्ररूपेण जीवामः इति। पूर्वप्रधानमन्त्रिणः लाल बहादुर शास्त्रीवर्यस्य अद्य जन्मजयन्ती अस्ति। लाल बहादुर शास्त्रीवर्यस्य जन्म 4अधिक-1900तमे वर्षे अक्टोबर् मासस्य 2 दिनाङ्के उत्तरप्रदेशस्य मुगलसराय इत्यत्र अभवत्। लाल बहादुर शास्त्रीवर्यस्य कार्यैः, विचारैः च भारतस्य स्वतन्त्रतासङ्ग्रामे अनन्तरं च देशे महती भूमिका निभालिता। लाल बहादुर शास्त्रीवर्यः विनम्रतायाः पर्यायरूपम् इति मन्यते। लाल बहादुर शास्त्रिणा 65-उत्तर-1900तमे वर्षे भारत-पाकिस्तान-युद्धावधौ जय जवान जय किसान इति उद्घोषः दत्तः आसीत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रपितुः महात्मा गान्धीवर्यस्य 54-उत्तरैकशततमजन्मजयन्त्यवसरे देशवासिनः अभिनन्दनं कृतवती। राष्ट्रपतिः अवदत् यत् महात्मा गान्धी सर्वेभ्यः स्वतन्त्रतासङ्ग्रामे भागं ग्रहीतुं प्रेरितवान्। तस्य आन्दोलनेन इतिहासस्य दिशा प्रवर्तिता, स्वतन्त्रता च अवाप्ता। स्वीयसन्देशे महात्मा गान्धेः आदर्शैः विश्वासाय सत्याहिंसयोः नूतनमार्गः प्रदर्शितः। तया उक्तं यत् महात्मा गान्धीवर्येण स्वीयजीवने न केवलम् अहिंसायै अपितु स्वच्छता, महिलाशक्तीकरणम्, आत्मनिर्भरता, कृषकाधिकारः इत्यादि विषयाः अपि सबलं प्रतिपादिताः। अस्पृश्यता, सामाजिकभेदभावः, अशिक्षा इत्येतं विरुध्य अपि सङ्घर्षः कृतः। उपराष्ट्रपतिः जगदीप धनखडवर्यः अपि गान्धीजयन्त्यवसरे देशवासिनः अभिनन्दितवान्।
स्वीय संदेशे उपराष्ट्रपतिना उक्तं यत् महात्मगान्धेः सत्यस्य अहिंसायाः सिद्धान्ताः औपनिवेशिकशासनात् मुक्त्यर्थं भारतस्य स्वाधीनतासङ्घर्षे मार्गदर्शकरूपेण सिद्धाः अभवन्। तेनोक्तं यत् स्वतन्त्रतायै समानतायै च बापूवर्यस्य अथकप्रयासाः न केवलं भारताय अपितु वैश्विकसमुदायाय अपि प्रेरणापुञ्जभूताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजस्थान मध्यप्रदेशराज्ययोः प्रवासे भविष्यति। सः अद्य राजस्थानराज्यस्य चित्तौडगढनगरम् अथ मध्यप्रदेशस्य ग्वालियरनगरं गमिष्यति। प्रधानमन्त्री मोदी चित्तौडगढ इत्यत्र प्रायः 7,000 कोटिरूप्यकाणां विभिन्नाः विकासपरियोजनानाम् आधारशिलां शिलान्यासं च करिष्यति। प्रधानमन्त्री तत्र मेहसाणा, भटिण्डा, गुरदासपुर इति क्षेत्रेभ्यः गैस पाइपलाइन इत्येतां सुविधां समर्पयिष्यति। एतस्य पाइपलाइन इत्यस्य निर्माणं प्रायः 4,400 कोटिरूप्यकैः जातम्। तत्रैव प्रधानमन्त्री आबू मार्गस्थितं HPCL इत्यस्य LPG केन्द्रम् अपि लोकार्पयेत्। अन्याः अपि विकासपरियोजनाः तत्र उपायनीकरिष्यति प्रधानमन्त्री। प्रधानमन्त्री मोदी मध्यप्रदेशे प्रायः 19,000 कोटिरूप्यकाणां परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। प्रधानमन्त्री दिल्ली-वडोदरा द्रुतगामी राजमार्गं राष्ट्राय समर्पयिष्यति। एषः मार्गः प्रायः 9,11,000 कोटिमितराशेः निर्मितः अस्ति। प्रधानमन्त्री प्रायः 9,000 पञ्चानां पृथक् पृथक् राजमार्गपरियोजनानाम् आधारशिलाम् अपि स्थापयिष्यति। अस्मिन् अवसरे प्रधानमन्त्री ग्रामीणावासयोजनान्तर्गतं निर्मितानां 2.2 लक्षाधिकानां गृहाणां गृहप्रवेशस्य शुभारम्भः प्रधानमन्त्रिणा मोदिना करिष्यते। प्रधानमन्त्री जलजीवनाभियानेन, आयुष्मान् भारत इत्यनेन, स्वास्थ्यावसंरचनाभियानेन च सम्बद्धानां विकासपरियोजनानां शिलान्यासमपि तत्र करिष्यति। दिल्ली स्थिते भाजपा दलस्य मुख्यालये दलस्य केन्द्रीय निर्वाचन समितेः उपवेशनम् अभवत्। उपवेशने प्रधानमन्त्री नरेन्द्र मोदी अपि सम्मिलितः अभवत्। उपवेशने दलाध्यक्षः JP नड्डाः, केन्द्रीय गृहमन्त्री अमितशाहः, दलस्य अन्यवरिष्ठनेतारः च भागं गृहीतवन्तः। उपवेशनावधौ राजस्थान-छत्तीसगढ-राज्ययोः विधानसभानिर्वाचनविषये चर्चा अभवत्। उभयोः राज्ययोः वरिष्ठाः भाजपादलनेतारः अपि तत्र सम्मिलिताः अभवन्। ऋतुविभागस्य सूचनानुसारं बिहार, झारखंड, ओडिशा, छत्तीसगढ़, केरल इत्येतेषु राज्येषु अद्य अतिवृष्टेः संभावना अस्ति। आगामिषु 3 दिनेषु असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, अरुणाचल प्रदेश इत्येतेषु राज्येषु अपि अतिवृष्टिः भवितुम् अर्हति। क्रोएशिया देशस्य राजधान्यां जाग्रेब नगरे वेस्टिन नाम्नः 5-तारकीय भोजनावासस्य पैनोरमा कक्षे संस्कृतदिवसः अथ च हिन्दीदिवसः समायोजितः। यूरोप महादेशस्य विश्वविद्यालयेषु ऑगस्ट-सेप्टेम्बर मासयोः छात्रेभ्यः ग्रीष्मावकाशः प्रदीयते उत वा परीक्षाः आयोज्यन्ते इति हेतोः श्रावणपूर्णिमायाः स्थाने हिन्दीपक्षस्य अङ्गत्वेन विलम्बेन तत्र संस्कृतदिवसः आयोजितः। हिंदी-संस्कृत-भाषयोः छात्रैश्च अनेके कार्यक्रमाः तत्र प्रस्तुताः। क्रोएशिया-देशे भारतस्य राजदूतः श्रीराजकुमारः श्रीवास्तवः, जापानस्य राजदूतः ईशो मसातो महोदयश्च अवसरेऽस्मिन् उपातिष्ठताम्। डॉक्टर चंद्रभूषण झा महोदयः संसूचयति यत् जाग्रेब विश्वविद्यालये संस्कृतस्य अध्ययनं प्रायः 1,500 वर्षेभ्यः पूर्वं प्रारब्धं, परञ्च संस्कृतदिवसायोजनं विगतवर्षादेव परिपाल्यते। कार्यक्रमे नैके भारतीयप्रवासिनः, क्रोएशिया निवासिनः अथ च क्रोएशिया भारतीयसभायाः, क्रोएशिया हिन्दूसभायाः च सदस्याः, भारतीयदूतावासस्य अधिकारिणः, जाग्रेब विश्वविद्यालयस्य साम्प्रतिकाः प्राक्तनाश्च छात्राः उपस्थिताः आसन्। प्राच्यविद्याविभागाध्यक्षः प्रोफेसर इवान एन्द्रियानिच महोदयः विभागस्य छात्राणां, प्राध्यापकानां च परिश्रमं भूरिशः प्रशंसितवान्। डॉक्टर चंद्रभूषण झा महोदयेन तोटक छन्दसि विरचितानि प्रार्थनापद्यानि डॉक्टर मीनू कृष्ण महोदयायाः निर्देशने गायतां छात्राणां सुमधुरा प्रस्तुतिः क्षणम् अत्र प्रेक्ष्यताम्।
स्पेन् देशस्य दक्षिणपूर्ववर्ति भागे कस्मिंश्चित् नाइट क्लब इत्यत्र अग्निकारणेन न्यूनातिन्यूनं 13 जनाः मृताः। एषा घटना मूर्खिया नगरस्य अस्ति। अग्नेः कारणम् एतावता अपि न स्पष्टं। यदा तत्र अग्निः प्रज्वलितः तदा नाइट क्लब इत्यत्र सम्मर्दः आसीत्। मृतकानां संख्या वृद्धा स्यात् इति आशंका अस्ति। आपत्सेवाधिकारिणः सततं तस्मिन् भवने अन्वेषणं कुर्वन्तः सन्ति। 14 जनाः अधुनापि लुप्ताः सन्ति। चीनदेशस्य हाङ्गझू नगरे 19 एशिया क्रीडासु भारतस्य स्वर्णिमयात्रा अनुवर्तते। एशिया क्रीडासु गतदिने भारतेन एकस्मिन्नेव दिने सर्वाधिकपदकानि विजित्य इतिहासः रचितः। तत्र 3 स्वर्णपदकानि समेत्य 15 पदकानि अर्जितानि। अद्य तावत् एथलेटिक्स्, अश्वारोहणं, टेबल टेनिस् इत्येताः क्रीडाः समेत्य अन्यक्रीडाभ्यः अपि पदकार्जनस्य आशा अस्ति। 19तमीया एशिया क्रीडासु उत्तम प्रदर्शनात् परं देशं प्रति आगमनसमये भारतीयक्रीडकानां भव्यस्वागतं विहितं। दिल्लीस्थिते वायुयानपत्तने लक्ष्यभेदक्रीडकेषु दिव्या, मानिनी कौशिकः, अखिल शेरोनः, रिदम साङ्गवानः इत्येषां भव्यस्वागतम् अभवत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।